श्री अस्तवः पञ्चस्तव्याम् श्रीवत्सचिन्नमिश्रेभ्यो नम उक्ति मधीमहे यदुक्तयस्त्रयी कंठे यान्ति मंगलसूत्रताम्। स्वस्ति श्रीरदिशतादशेष जगतां सर्गोपसर्गस्थिति स्वर्गं दुर्गतिमापवर्गिकपदं सर्वं च कुर्वन् हरिः यस्यावीक्ष्यमुखं तदिङ्गितपराधीनो विधत्ते खिलम् क्रीडेयं खलु नान्यथास्य रसदा स्यादेकरस्यातया। हे श्रीदेवि समस्तलोकजननीं त्वं स्तोतुमीहामहे युक्तां भावय भारतीं प्रगुणय प्रेम प्रधानं धियम् भक्तिं वर्धय नन्दयाश्रितमिमं दासं जनं तावकम् लक्ष्यं लक्ष्मीकटाक्षवीचि विश्रितेस्ते श्याम चामी वयम् स्तोत्रं नाम किमामनन्ति कवयो यद्यन्यदीयान् गुणान्यत्र त्वसतोधिरोप्य भणिति सा तर्हि वन्ध्या त्वयि सम्यक् सत्यगुणाभिवर्णनमथो ब्रूयुः कथं तादृशी वाग्वाचस्पतिनापि सख्यरचना त्वत्सद्गुणार्णो निधौ ये वाचां मनसां च दुर्ग्रहतया ख्याता गुणास्तावकाः तानेव प्रतिसाम्बुजिह्वमुदिता है मामिका भारती हास्यं तत्तु न मन्महे न हि चकुर्येकाखिलां चन्द्रिकां नालं पातुमिति प्रगृह्य रशनामासीत सत्यां त्रिषि शोधीयानपि दुष्टबुद्धिरपि निःस्नेहोऽप्यनीहोऽपि ते कीर्तिं देवि लिहन्नहं न च बिभेम यज्ञो न जिह्रेमि च दुष्येत् सा तु न तावता न हि शुना लीडापि भागीरथी दुष्येच्छ्वापि न लज्जते न च बिभेत्यार्तिस्तु साम्येक्षुणः ऐश्वर्यं महदेववाल्पमथवा दुष्येत पुंसां हि यत्तल्लक्ष्म्या समुदीक्षणात् तव यतः सार्वत्रिकं वर्तते तेनैतेन न विस्मयेमहि जगन्नाथोऽपि नारायणो धन्यं मन्यत ईक्षणा तव यतः स्वात्मानमात्मेश्वरः ऐश्वर्यं यदशेष पुंसि यदिदं सौन्दर्यलावण्ययो
रूपं यच्च हि मंगलं किमपि यल्लोके सदित्युच्यते तत् सर्वं त्वदधीनमेव यदता श्रीरित्यभेदेन वा यद्वा श्रीमदितीदृशेन वचसा देवी प्रथामश्नुते देवी त्वन्महिमावधीर्ण हरिणानापि त्वया ज्ञायते यद्यप्येवमथापि नैव युवयोः सर्वज्ञता हीयते यन्नास्त्येव तदज्ञतामनुगुणं सर्वज्ञताया विदुर व्योमां भोजमिदन्तया किल वेदन् भ्रान्तोऽयमित्युच्यते लोके वनस्पति बृहस्पति तारतम्यम् यस्याः प्रसाद परिणाममुदाहरन्ति सा भारती भगवती तु यदीयदासी तां देवदेव महिषीं श्रियमाश्रयाम यस्याः कटाक्ष मृदु वीक्षण दीक्षणेन सद्य समुल्लसित पल्लव मुल्ललास विश्वं विपर्यय समुत्थ विपर्ययम् प्राक् तं देवदेव महिषीं श्रियमाश्रयामः यस्याः कटाक्ष वीक्षाक्षण लक्ष्यम् लक्षिता महिषास्यु श्रीरंगराज महिषी सा मामपि विच्छतां लक्ष्मी अरवांचो यत पद सरसिज द्वंद्वमाश्रित्य पूर्वी मूर्ध्ना यस्यान्वयमुपगता देशिका मुक्तिमापु सोयं रामानुजमुनिरपि श्वीयमुक्तिं करस्थं यत् संबंधादमनुत कथं वर्ण्यते कूरनाथ ओम श्रीयस्तवः पञ्चस्तव्यां स्तोत्रं संपूर्णम्। अगर आपको वीडियो पसंद आया हो तो हमारे चैनल को लाइक और सब्सक्राइब जरूर करें। धन्यवाद।